प्रियवरदस्य प्रियपुत्रभूदाद् आग्नित्रराजा सुविदोकिनाभिः त्वां दृष्ट्वा निष्ठदमिष्टिमध्ये तदैव दुष्ट्यै कृतज्ञकर्मा अभीष्टदस्तक्रमुनीश्वरैत्वं राज्ञ सतुल्यं सुमत्यमानः स्वयं जनिष्ये अमिति प्रवाणः तिरो ददा पर्हिषि विश्वमूर्ते नाभिप्रिया यामदमेरुदेव्यां त्वमं सदो पुरुषभाविधाने आलोकसामान्यगुणप्रभाव प्रभाविदाशेषजनप्रमोदः द्वयी त्रिलोकी प्रतिराज्यपारं निधाय नाभिसहस्मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी पदखिलानन्दपदं पदं दे इन्द्रस्तुकर्ष कृतामवर्षाद् ववर्षनास्मिन् न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन यददातु वर्षम् जितेन्द्रदत्तां कमनीं जयन्ती मदोत्तसर्णात् मरदाशयो अभि अगीनसत्र सदं दधुजानो नेषां सुधीतो परदो अत्र जन्मा नवा भवन् योगि वरा नवान्ये द्वबालयन् वारदवर्षकण्डान् सैगाद्वदिशीति सवशेषपुत्राः तवो बलात् भूसुरभूयमीयुः उक्त्वा सुदोप्योदमुनीन्द्रमध्ये विरक्तिभक्त्यन् विदमुक्तिमार्गम् स्वयं कदः पारम हंसवृत्तिम् अदा जडोन्मत्तपिशाचर्याम् परात्मभूतो विपरोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विहारहीनो विचचार कृष्णाम् महीमहीनात्मरसा विलीनः सयुव्रतम् को मृगकागसर्याम् स्थिरम् शरन्नाप्य परम् स्वरूपम् दवाङ्गृदाङ्गकुडकासले त्वम् ताभान् ममापा गुरुवादनाद